हरिः ओं सप्तमे ब्राह्मणे उपनेताय पञ्चमे ब्रह्मवर्चसामं नवमे दशविक्कामम् एकादशे क्षत्रियं द्वादशे वैश्यं यानि षोडशोपनेतारे ओमित्यक्रे व्याहरेरे नमैति पश्चारे नारायणाय ओमित्येकाक्षरं नमैति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणशाष्टाक्षरं पदं यो वै नारायणशाष्टाक्षरं पदमध्येति अनवप्रव सर्वमायुरेति विन्दते राजावद्यं रायश्लोषं गौभद्यं ततोमृतस्वमश्नुते ततोमृतस्वमश्नुते इति तया सरासरशिरोभिरामया समेयुरा उत्तमराजगण्णया अतीव रामशुशुभेति कान्तमया विभुश्रिया विष्णुर्वमेश्वरा वृन्दावनं भगवतो कृष्णेनाभिष्टकर्मणा शुभेन मनुषाद्यामं कवामृद्धिमभिषदात् अधर्मनिष्ठोऽस्मि रसात्मवेदि न भक्तिमान् तच्चरणारविन्दे अहीदिनो अनिन्नगिरिजरण्य तत्पादमूलं शरणं प्रपद्ये अखिलभुवनजन्मस्तेव बङ्गादिलीले विनतविबुधबोधप्रातरक्षयितु दीक्षै सुरशिवरदीप्ते ब्रह्मणे श्रीनिवासे भवद मम परस्मिन् क्षेमशी भक्तिरूपा श्रीमाधवाङ्गिरजलजद्वै नित्यसेवा प्रेमाविलासे परामृशपादभक्तं रामाविलोकहरमात्मदाश्रितानां रामानुजं प्रणमामि मूर्ध्ना श्रीमाधवाङ्गिरजलजद्वै नित्यसेवा प्रेमाविलासे परामृशपादभक्तं रामाविलोकहरमात्मदाश्रितानां रामानुजं प्रणमामि मूर्ध्ना. ओम कृष्णाय नमः, कमलानाथाय नमः, वासुदेवाय नमः, सनातनाय नमः, वासुदेवात्मजाय नमः, पुण्याय नमः, लीलामानसविग्रहाय नमः, श्रीवत्सकौस्तुभधराय नमः, यशोदवत्सलाय नमः, हरये नमः, चतुर्भुजात चक्रादिगङ्गा सदायुधाय नमः, देवकी नन्दनाय नमः, श्रीशाय नमः, नन्दगोपप्रियात्मजाय नमः, यमुनावेगसंहारिणे नमः, बालाभद्रप्रियानुजाय नमः, भूतनादिविदायकाय नमः, सकटासुरभञ्जनाय नमः, नन्दव्रजजनादिने नमः, सच्चिदानन्दविग्रहाय नमः, नवनीत बलिब्जाङ्गाय नमः, नवनीतलडाय नमः, नगाय नमः, नवनीतनवहाराय नमः, मुसुगन्धप्रसादकाय नमः, षोडशाब्दीश्वराय नमः, विभङ्गे मधुराकृतये नमः, सुखवासृतब्दीन्दवे नमः, गोविन्दाय नमः, योगितं पदये नमः, वज्रवाडासराय नमः, आनन्दाय नमः, धेनुकासुरभञ्जनाय नमः, त्रिनिक्तभद्राय नमः, यमलार्जुनभञ्जनाय नमः, उत्तालपेत्रे नमः, संसारसभाकृताय नमः, गोपगोपीशनाय नमः, योगिने नमः, कोटिसूर्यसमप्रभाय नमः, इलापदये नमः, परस्मै ज्योतिषे नमः, यादवेन्द्राय नमः, यादुपुराय नमः, वडमालिने नमः, पीतवाससे नमः, पारिजातबहरागाय नमः, गोवर्धनलोत्रे नमः, गोपालाय नमः, सर्वबालकाय नमः, अजाय नमः, निरञ्जनाय नमः, कामजनकाय नमः, कन्दलोचनाय नमः, मधुग्ने नमः, मधुरानाथाय नमः, द्वारकानायकाय नमः, बलिने नमः, वृन्दावनाथसञ्चारिणे नमः, तुलसीदामभूषणाय नमः, श्यामहनेन्द्रनेत्रे नमः, नरनारायणात्मकाय नमः, कुब्जागणसुन्दरभद्राय नमः, मायिने नमः, परमपुरुषाय नमः, मुष्टिकासुर साणूरमल्युद्धविशराधाराय नमः, संसारण नवर्णिने नमः, कंसाराय नमः, मुरारये नमः, नरकान्तकाय नमः, अनादिब्रह्मचारिणे नमः, कृष्णव्यस्कराय नमः, शिशुबालशिरश्चेत्रे नमः, दुर्योधनकुलान्तकाय नमः, विदराप्रदाय नमः, विश्वरूप प्रदर्शकाय नमः, सत्यवासुदे नमः, सत्यसङ्कल्पाय नमः, सत्यवामारदाय नमः, जैने नमः, सुभद्रापूर्वजाय नमः, विष्णवे नमः, भीष्ममुक्तिप्रदायकाय नमः, जगद्गुरवे नमः, जगन्नाथाय नमः, वेणुनाथविशारदाय नमः, वृषासुरवंशिने नमः, बाणासुरगणान्तराय नमः, युधिष्ठप्रदात्रे नमः, बर्हिबर्हावदांसकाय नमः, पार्थसारथये नमः, अव्यक्ताय नमः, गीतामृतमहेतते नमः, कालीय मणीय श्रीपदभुजाय नमः, दामोदराय नमः, यज्ञमोत्रे नमः, दानवेन्द्रविनाशकाय नमः, नारायणाय नमः, परब्रह्मणे नमः, पन्नगासनवाहनाय नमः, जलाक्रीडसमास्तगोपीसुरतपराहराय नमः, पुण्यश्लोकाय नमः, तीर्थपादाय नमः, वेदवेद्याय नमः, दयानिधये नमः, सर्वदेवात्मकाय नमः सर्वग्रहरूपिण्ये नमः परात्पराय नमः केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः अश्वत्थनारायण कृष्णगिरिडस्वामिने नमः नानाविध तुलसीधर पूजां समर्पयामि। தொங்க உடம்பை பார்த்துக்குவோம். எல்லாமே ரொம்ப ஸ்ட்ரென்னாக இருக்கும். ஆமாம், கற்பூர ஆரத்தி தானே. நீயே காமி. இல்லை பண்ணு. உங்களுக்கு செல்லு.